ॐ श्री गणेशाय नमः। अथ श्री हनुमत्कवचम् विनियोगः। अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप्छन्दः, श्रीराम ऋषिः, श्रीहनुमान् देवता, आञ्जनेय इति शक्तिः, वातात्मजेति दैवतं बीजम्, श्रीहनुमानिति मन्त्रः, मर्कटराडिति कीलकम्, वज्रकायीति कवचम्, बलवानिति योनिः, दृष्टायुधेति अस्त्रम्। सर्वकारसिद्ध्यर्थे जपे विनियोगः। ध्यानम्। ध्यायेद्बालदिवाकरद्युतिनिभाम् देवारिदर्पापहम् देवेन्द्रप्रमुखं समस्तयशसां देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुताम् सुव्यक्ततत्त्वप्रियाम् संरक्तारुणलोचनं पवनजम् पीताम्बरालङ्कृताम्। ॐ श्रीहनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय हुं हुं फट् स्वाहा। प्राच्यां वज्रतनुः पातु आग्नेयामग्निराजितः, याम्यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः, नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः, वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः, पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान्, ईशान्यामीशशं पातु पातु यत्नेन नान्यथा, त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः, कर्णौ पात्युपकर्णस्यास्तथा शिन्यक्षसंहरः, हनुमान् मे हनुं पातु नासिकाङ्घ्रिमनासिजित्, चतुर्वक्त्रहरो वक्त्रां पातु दन्तानि सर्वदा, शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः, भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः, अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारिकः, नखान्नखायुधः पातु कङ्कनी भञ्जत्स्तनौ, वक्षः पात्वस्वं महोदरहरोदराम्, केसरी नन्दनो मध्यम् पातु पूर्वं प्रयत्नतः, नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान्, पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः, गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः, ऊरु पात्वहितः भञ्जनो ग्रामसत्वरः, स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः, दैत्यानां शीर्षविन्यस्त पादः पात्वनिशं पदौ, यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा, रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे, अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः, सन्ध्यां सन्ध्यानकारण्यां रामायानीय दत्तवान्, सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जया, जले ग्रहहरः पातु वने लङ्कावनान्तकृत्। स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः। सङ्ग्रामे बलवान् पातु अग्नौ लङ्कापिदाहकः। गृहे मां पातु सर्वत्र कदली वनमन्दिरः। हनुमद्कवचं यस्तु पठेद्विद्वान् विचक्षणः। तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा। ध्यानम् ध्यायेद्बालदिवाकरद्युतिनिभां देवारिदर्पापहम् देवेन्द्रप्रमुखं समस्तयशसां देदीप्यमानं रुचा। सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियाम् संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृताम्। ॐ श्रीहनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय हुं हुं फट् स्वाहा। प्राचां वज्रतनुः पातु आग्नेयामग्निराजितः। यां यां पात्वञ्जनी पुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः। वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः। पातु लक्ष्मण शोकघ्नो गमनः सर्वदा महान्। ऐशान्यामीशं पातु पातु यत्नेन नान्यथा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः। कर्णो पातिपकर्णस्यास्तथा शिन्यक्षसंहरः। हनुमान् मे हनु पातु नासिकाङ्घ्रिमनासिजीत्। चतुर्वक्त्रहरो वक्त्रां पातु दन्तानि सर्वदा। शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः। भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारिकः। नखान्नखायुधः पातु कङ्कनी भञ्जत्स्तनौ। वक्षः पात्वस्वं वक्षघ्नो महोदरहरोदराम्। केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः। ऊरु पात्वहितः भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः। दैत्यानां शीर्षविन्यस्त पादः पात्वनिशं पदौ। यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे। अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामायानीय दत्तवान्। सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जया। जले ग्रहहरः पातु वने लङ्कावनान्तकृत्। स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः। सङ्ग्रामे बलवान् पातु अग्नौ लङ्कापिदाहकः। गृहे मां पातु सर्वत्र कदली वनमन्दिरः। हनुमद्कवचं यस्तु पठेद्विद्वान् विचक्षणः। तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा। ध्यानम् ध्यायेत् बालदिवाकरद्युतिनिभां देवानि दर्पापहम् देवेन्द्रप्रमुखं समस्तयशसां देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियाम् संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम्। ॐ श्रीहनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय हुं हुं फट् स्वाहा। प्राचां वज्रतनुः पातु आग्नेयामग्निराजितः याम्यां पात्वञ्जनी पुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः। पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान्। ऐशान्यामीशं पातु पातु यत्नेन नान्यथा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः। कर्णो पातिपकर्णस्यास्तथा शिन्यक्षसंहरः। हनुमान् मे हनु पातु नासिकाङ्घ्रिमनासिजीत्। चतुर्वक्त्रहरो वक्त्रां पातु दन्तानि सर्वदा। शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः। भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारिकः। नखान्नखायुधः पातु कङ्कनी भञ्जत्स्तनौ। वक्षः पात्वस्वमवक्षघ्नो महोदरहरोदराम्। केसरी नन्दनो मध्यम् पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः। ऊरु पात्वहितः भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः। दैत्यानां शीर्षविन्यस्त पादः पात्वनिशं पदौ। यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयः ध्वंसी रोमकूपानि पातु मे। अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामायानीय दत्तवान्। सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जया। जले ग्रहहरः पातु वने लङ्कावनान्तकृत्। स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः। सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः। गृहे मां पातु सर्वत्र कदली वनमन्दिरः। हनुमद्कवचं यस्तु पठेद्विद्वान् विचक्षणः। तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा। ध्यानम् ध्यायेत् बालदिवाकरद्युतिनिभां देवानि दर्पापहम् देवेन्द्रप्रमुखं समस्तयशसां देदीप्यमानं रुचा। सुग्रीवादिसमस्तवानरयुतम् सुव्यक्ततत्त्वप्रियाम् संरक्तारुणलोचनं पवनजम् पीताम्बरालङ्कृताम्। ॐ श्रीहनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय हुं हुं फट् स्वाहा। प्राचां वज्रतनुः पातु आग्नेयामग्निराजितः याम्यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः। वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः। पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान्। ऐशान्यामीशं पातु पातु यत्नेन नान्यथा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः। कर्णो पातिपकर्णस्यास्तथा शिन्यक्षसंहरः। हनुमान् मे हनु पातु नासिकाङ्घ्रिमनासिजीत्। चतुर्वक्त्रहरो वक्त्रां पातु दन्तानि सर्वदा। शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः। भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारिकः। नखान्नखायुधः पातु कङ्कनी भञ्जत्स्तनौ। वक्षः पात्वस्वं वक्षघ्नो महोदरहरोदराम्। केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः। ऊरु पात्वहितः भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः। दैत्यानां शीर्षविन्यस्त पादः पात्वनिशं पदौ। यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे। अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामायानीय दत्तवान्। सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जया। जले ग्रहहरः पातु वने लङ्कावनान्तकृत्। स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः। सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः। गृहे मां पातु सर्वत्र कदली वनमन्दिरः। हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः। तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा। ध्यानम् ध्यायेद्बालदिवाकरद्युतिनिभां देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसां देदीप्यमानं रुचा। सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियां संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृताम्। ॐ श्रीहनुमते महापराक्रमाय सर्वकार्याणि इमानि। मम साधै हुं हुं फट् स्वाहा। प्राचां वज्रतनुः पातु आग्नेयामग्निना जितः। याम्यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः। वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः। पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान्। ऐशान्यामीशं पातु पातु यत्नेन नान्यथा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः। कर्णो पातिपकर्णस्यास्तथा शिन्यक्षसंहरः। हनुमान् मे हनु पातु नासिकाङ्घ्रिमनासिजीत्। चतुर्वक्त्रहरो वक्त्रां पातु दन्तानि सर्वदा। शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः। भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारिकः। नखान्नखायुधः पातु कङ्कनी भञ्जत्स्तनौ। वक्षः पात्वस्वमवक्षघ्नो महोदरहरोदराम्। केसरी नन्दनो मध्यम् पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः। ऊरु पात्वहितः भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः। दैत्यानां शीर्षविन्यस्ता पादः पात्वनिशं पदौ। यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे। अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामायानि यदत्तवान्। सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जया। जले ग्रहहरः पातु वने लङ्कावनान्तकृत्। स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः। सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः। गृहे मां पातु सर्वत्र कदली वनमन्दिरः। हनुमद्कवचं यस्तु पठेद्विद्वान् विचक्षणः। तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा। ध्यानम् ध्यायेद्बालदिवाकरद्युतिनिभाम् देवारिदर्पापहम् देवेन्द्रप्रमुखं समस्तयशसां देदीप्यमानं रुचा। सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियाम् संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृताम्। ॐ श्रीहनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधै हुं हुं फट् स्वाहा। प्राचां वज्रतनुः पातु आग्नेयामग्निना जितः। याम्यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामभ्यिलङ्घनः। वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः। पातु लक्ष्मण शोकघ्नो गमनः सर्वदा महान्। ऐशान्यामीशं पातु पातु यत्नेन नान्यथा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः। कर्णो पातिपकर्णस्यास्तथा शिन्यक्षसंहरः। हनुमान् मे हनु पातु नासिकाङ्घ्रिमनासिजीत्। चतुर्वक्त्रहरो वक्त्रां पातु दन्तानि सर्वदा। शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः। भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारिकः। नखान्नखायुधः पातु कङ्कनी भञ्जत्स्तनौ। वक्षः पात्वस्वमवक्षघ्नो महोदरहरोदराम्। केसरी नन्दनो मध्यम् पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः। ऊरु पात्वहितः भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः। दैत्यानां शीर्षविन्यस्त पादः पात्वनिशं पदौ। यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे। अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामायानि यदत्तवान्। सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जया। जले ग्रहहरः पातु वने लङ्कावनान्तकृत्। स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः। सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः। गृहे मां पातु सर्वत्र कदली वनमन्दिरः। हनुमद्कवचं यस्तु पठेद्विद्वान् विचक्षणः। तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा। ध्यानम् ध्यायेद्बालदिवाकरद्युतिनिभां देवारिदर्पापहम् देवेन्द्रप्रमुखं समस्तयशसां देदीप्यमानं रुचा। सुग्रीवादिसमस्तवानरयुतां सुव्यक्ततत्त्वप्रियाम् संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृताम्। ॐ श्रीहनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय हुं हुं फट् स्वाहा। प्राचां वज्रतनुः पातु आग्नेयामग्निनाजितः। याम्यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामभ्यिलङ्घनः। वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः। पातु लक्ष्मण शोकघ्नो गमनः सर्वदा महान्। ऐशान्यामीशं पातु पातु यत्नेन नान्यथा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः। कर्णो पाति कर्णस्यास्तथा शिन्यक्षसंहरः। हनुमान् मे हनु पातु नासिकाङ्घ्रिमनासिजीत्। चतुर्वक्त्रहरो वक्त्राम् पातु दन्तानि सर्वदा। शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः। भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारिकः। नखान्नखायुधः पातु कङ्कनी भञ्जत्स्तनौ। वक्षः पात्वस्वं वक्षघ्नो महोदरहरोदराम्। केसरी नन्दनो मध्यम् पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः। ऊरु पात्वहितः भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः। दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ। यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे। अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामायानि यदत्तवान्। सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जया। जले ग्रहहरः पातु वने लङ्कावनान्तकृत्। स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः। सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः। गृहे मां पातु सर्वत्र कदली वनमन्दिरः। हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः। तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा। ध्यानम् ध्यायेद्बालदिवाकरद्युतिनिभाम् देवारिदर्पापहम् देवेन्द्रप्रमुखं समस्तयशसां देदीप्यमानं रुचा। सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियाम् संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृताम्। ॐ श्रीहनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय हुं हुं फट् स्वाहा। प्राचां वज्रतनुः पातु आग्नेयामग्निनाजितः। याम्यां पात्वञ्जनी पुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः। वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः। पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान्। ऐशान्यामीशं पातु पातु यत्नेन नान्यथा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः। कर्णो पाति कर्णस्यास्तथा शिन्यक्षसंहरः। हनुमान् मे हनु पातु नासिकाङ्घ्रिमनासिजीत्। चतुर्वक्त्रहरो वक्त्राम्। पातु दन्तानि सर्वदा। शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः। भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारिकः। नखान्नखायुधः पातु कङ्कनी भञ्जत्स्तनौ। वक्षः पात्वस्वं वक्षघ्नो महोदरहरोदराम्। केसरी नन्दनो मध्यम् पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः। ऊरु पात्वहितः भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः। दैत्यानां शीर्षविन्यस्त पादः पात्वनिशं पदौ। यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे। अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामायानीय दत्तवान्। सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जया। जले ग्रहहरः पातु वने लङ्कावनान्तकृत्। स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः। सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः। गृहे मां पातु सर्वत्र कदली वनमन्दिरः। हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः। तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा। ध्यानम् ध्यायेद्बालदिवाकरद्युतिनिभां देवारिदर्पापहम् देवेन्द्रप्रमुखं समस्तयशसां देदीप्यमानं रुचा। सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियाम् संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम्। ॐ श्रीहनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय हुं हुं फट् स्वाहा। प्राचां वज्रतनुः पातु आग्नेयामग्निराजितः। याम्यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः। वायव्यां वायुजः पातु प्रयत्नेनोत्तराद्दिशः। पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान्। ऐशान्यामीशं पातु पातु यत्नेन नान्यथा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः। कर्णौ पात्युपकर्णस्यास्तथा शिन्यक्षसंहरः। हनुमान् मे हनु पातु नासिकाङ्घ्रिमनासिजीत्। चतुर्वक्त्रहरो वक्त्रां पातु दन्तानि सर्वदा। शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः। भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य। वर्णाङ्गुलीयधारिकः। नखान्नखायुधः पातु कङ्कनी भञ्जत्स्तनौ। वक्षः पात्वश्वमवक्षघ्नो महोदरहरोदराम्। केसरी नन्दनो मध्यम् पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदं पातु गुह्यं गुह्यसत्लिङ्गकः। ऊरु पात्वहितः भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः। दैत्यानां शीर्षविन्यस्त पादः पात्वनिशं पदौ। यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे। अहनि पात्वहिताबध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामायानि यदत्तवान्। सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जया। जले ग्रहहरः पातु वने लङ्कावनान्तकृत्। स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः। सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः। गृहे मां पातु सर्वत्र कदली वनमन्दिरः। हनुमद्कवचं यस्तु पठेद्विद्वान् विचक्षणः। तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वरा।